त्वानि देव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तत् सकृत् स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वासप्ततितमः पाठः गतपाठः प्रवृत्तः अभूत्। अत्र सोमे सुम्यः इति सूत्रादारभ्य चर्चा प्रवृत्ता। तत्र सोमे सोम इति उपपदे सुञ् इति धातोः क्विप् प्रत्ययः भवति इति वयं दृष्टवन्तः। फलकं दर्शयामि। उदाहरणं तु तत्र साधितं सोमसुत् इति। किञ्च चतुर्विधः नियमः अत्र भवति इत्युक्तम्। अपि च इति काशिकानुसारम् उक्तम्, एवम् अग्रिमसूत्रेऽपि तथा भवति इत्युक्तम्। स च चतुर्विधः नियमः अपि चर्चितः। उपपदनियमः, धातुनियमः, कालनियमः, प्रत्ययनियमश्च इति चतुर्धः। ततः अग्नौचेः इति सूत्रं पठितम्। तत्र अग्नि इति उपपदे, कर्मण्युपपदे चिय धातोः क्विप् इति प्रत्ययः भवति अग्निचित् इति तत्र उदाहरणं साधितम्। ततः कर्मण्यज्ञाख्यायाम् इति सूत्रम् अस्माभिः पठितम्। कर्मण्युपपदे कर्मण्येव कारके चिनोतेः नाम उपपदं कर्मकारकम् अपेक्षितम्। अपि च यः क्विप् प्रत्ययः करणीयः तस्य कर्ता इति अर्थः न, अपि तु कर्म इत्येव अर्थः अपेक्षितः अस्य क्विपः। अतः कर्म उपपदमपि यत्र कर्मकारकभूतं भवति, यः प्रत्ययः अत्र विधीयते तस्य अर्थः अपि कर्म एव भवति इति। अज्ञाधारस्थलविशेषस्य आख्यायाम् यागादिषु प्रयुज्यते या अग्निः, अथवा कुत्रापि प्रसंगे प्रयुज्यते यः अग्निः, तस्य अग्नेः यः आधारः, कीदृशः सः आधारः? स्थलविशेषः। स्थलविशेषः नाम यज्ञकुण्डादिकं, यस्मिन् यज्ञकुण्डे होमादिकं क्रियते, तस्य आख्या नाम विवक्षा यदि भवति। वैदिकयागान् यदि वयं पश्यामः अथवा दृष्टवन्तः स्याम कदाचित्, तर्हि तेषु वैदिकयागेषु तत्र अ, कुण्डानां
यज्ञकुण्डानां भिन्ना भिन्ना आकृतिः भवति। आयताकाररूपेण कानिचन कुण्डानि भवन्ति एवं रीत्या, कानिचन कुण्डानि एवं त्रिभुजाकाराणि भवन्ति, कानिचन कुण्डानि गोलाकाराणि भवन्ति, कानिचन कुण्डानि तथा भवन्ति यस्य आकृतिः श्येनपक्षिणः आकृतेः इव भवति। अतः श्येन इव चितः, श्येन चित्, नाम अग्नेः, यज्ञाग्नेः आधारभूतः यः स्थलविशेषः, तस्य स्थलविशेषस्य चयनं चियचयने तथा कृतं यत् तस्य आकृतिः श्येनाकृतिः स्यात्। बह्व्यः आकृतयः सन्ति, एवमपि अस्ति, एवमपि अस्ति, एवमपि अस्ति। पुनः श्येन पक्षिणः आकृतियुक्तमपि एकं यज्ञकुण्डम् अस्ति। तर्हि तत्र यज्ञकार्यार्थं श्येनाकृतियुक्तं यद् यज्ञकुण्डम् अस्ति तस्य चयनं कृतम्। अतः एतादृश अज्ञाधारस्थलविशेषः कर्मभूतः, कर्तृभूतः नास्ति एषः, कर्मभूतः श्येन चित् भवति इति अत्र एतत् सूत्रम् अस्माभिः पठितम्, अस्य च एवम् अर्थः ज्ञातव्यः मन्ये। महोदय, कथं जानीमः तत्र कर्मणि कर्मभूतः अस्ति कर्तृभूतः नास्ति इति कथं जानीमः? प्रयोगेण, ओ एवं वा, अस्तु। विग्रहेण, आदौ तु प्रयोगः अस्ति। अपि च श्येन चित् इत्याख्यः यः कुण्डविशेषः अस्ति, आधारविशेषः वर्तते, सः क्वचित् कस्याञ्चित् क्रियायां कर्तृत्वेन न व्यवहृतः वाङ्मये। उदाहरणाय, तत्र बह्वीनां क्रियाणां कर्ता कश्चन भवति खलु। यथा देवदत्तः गच्छति, तत्र स्पष्टतया ज्ञायते गमनक्रियायां देवदत्तः कर्ता वर्तते इति। तथा रूपेण तत्र कुण्डस्य नाम श्येनचित् इति एतस्य प्रयोगः कर्तृरूपेण वाङ्मये कृतः न दृश्यते इत्यस्ति। अतः नाम अस्य अर्थः तथा कर्तृत्वेन न दृश्यते, अस्य व्युत्पत्ति लभ्यः यः अर्थः अथवा वाङ्मये व्यवह्रियमाणः यः अर्थः, अत एव विग्रहे श्येनः इव चितः इति विग्रहः कृतः। श्येनं चिनोति इति विग्रहः न कृतः, श्येनः इव चितः। क्षेणम् इव चिन्, ओ अस्तु, तर्हि कर्तृत्वे तत्र क्षेणं श्येनः चि- इव चितः इत्यत्र श्येनः कर्म एव, हा हा, अस्तु। श्येनः इति कर्म एव, परन्तु कर्मणि प्रयोगः अस्ति, श्येनः इव चितः। यथा मया ग्रामः गतः इति वद, सत्यं सत्यं सत्यम्, श्येनः अस्तु इव अस्तु। चितः। कैः कैः चितः इति भिन्नः विषयः, याज्ञिकैः अथवा जनैः अथवा कैश्चित् इति। अस्तु महोदय। अपि च क्विप्च इति सूत्रेण भवितुम् अर्हति, परन्तु पुनः किमर्थं कृतम् इति भवता उक्तं पूर्वस्मिन् कक्षे। केषाञ्चित् शब्दानामेव न न, कृते। अत्र तु क्विप्च इत्यनेन न निर्वाहः, हा, किमर्थं यतोहि न। अत्र तु विशिष्टः अर्थः अपेक्षितः। हा हा, अस्तु। सत्यम्, अस्तु। कर्मण्यज्ञाख्या अत्र अपेक्षितः। अतः विशिष्टे अर्थे तत्र एषः क्विप्
अस्तु महोदय, धन्यवादः। तथा अस्ति। अपि च पूर्वम् उक्ताः नियमाः तेऽपि अत्र अप्लै भवितुमर्हन्ति, त्रिविधाः चतुर्विधाः वा नियमाः, यथा तत्र अ, चिञ धातुः एव अपेक्षितः, पुनश्च सत्यम्। कर्म रूपम् उपपदमेव अपेक्षितम्, अपि च क्विप् धातोः अर्थः कर्ता नापेक्षितः, कर्म अपेक्षितः। एवं बहवः नियमाः अत्रापि भवितुमर्हन्ति। सूत्रस्य सार्थक्यम् अस्ति एव, अतः क्विप्च इत्यनेन निर्वाहः अस्मिन् विषये न कर्तुं शक्यते इति अस्ति विषयः। सम्यक् मान्यः? आं महोदय, अवगतम्। तर्हि एषः द्वासप्ततः पाठः आसीत् खलु? इदानीम् अस्माकं क्रमे त्रिसप्ततः पाठः आरब्धः भवति, अथवा त्रिसप्ततितमः पाठः आरब्धः भवति। अग्रे अग्रिमं सूत्रं वयं पठन्तः स्मः अधुना। कर्मणि निविक्रियः इति कृते कर्मणि इति सप्तमी विभक्तेः एकवचनान्तं भवति। इनि इति प्रथमा विभक्तेः एकवचनान्तं भवति, परन्तु प्रथमा अत्र न श्रूयते, लुप्तप्रथमान्तम् एतत् पदं वर्तते। विक्रियः इति तु तत्र पञ्चमी विभक्तेः एकवचनान्तम् अस्ति। धातोः प्रत्ययः परश्च एते अधिकाराः, किञ्च भूते इति अवान्तराधिकारः अपि अत्र प्रवर्तते। सूत्रस्य अर्थः उक्तः कर्मण्युपपदे इति। उपपदं कर्मकारकभूतम् अत्र अपेक्षितम्। विपूर्वात् नाम वि इति उपसर्गपूर्वकात् यः क्रीधातुः वर्तते, लुक्रीयद्रव्यविनिमये क्रियादिगणस्थः प्रथमः धातुः, अतः विपूर्वकात् क्रीणातेः इनि स्यात्, इनिरिति प्रत्ययः भवति, अथवा इनिः इति प्रत्ययः भवति, तस्य इन् इति अवशिष्यते। अत्र यद्यपि कर्मण्यण इत्यतः एव कर्मणि इत्यस्य अनुवर्तनं भवितुमर्हति, तथापि पुनः कर्मणि इति ग्रहणं नाम गतसूत्रे कर्मणि इति पठितं खलु, तस्य पाठः किमर्थः इति चेत् तत्र अ, हा कर्मणि हा कर्मण्यः न कर्मण्यज्ञाख्यायाम् इत्यत्र वयं किं कुर्मः? कर्मणि हनः इत्यतः कर्मणि इति स्वीकुर्मः, कर्मण्यण् इत्यतः न कर्मणि हनः इत्यतः कर्मणि इति स्वीकुर्मः। अत्रापि कर्मणि इति अस्ति, कुत्र? कर्मण्यज्ञाख्यायां। तर्हि पुनः कर्मणि ग्रहणं किमर्थमत्र? कर्तृकृत इति बाधनाय, नाम कर्मार्थे शक्विप् भवति। तर्हि कर्मणि हनः इति अत्रापि आगच्छत्येव खलु, कर्मणि निविक्रियः। पुनः अत्र कर्मणि इति ग्रहणं कुतः इति चेत्, पुनः कर्मणि ग्रहणम् अत्र एतदर्थं, यदि इनि विक्रियः इति यदि क्रियेत, तर्हि गतसूत्रस्य कर्मणि इत्येतस्यापि अत्र अनुवर्तनं स्यात्। कर्मणि हनः इत्यत्र कर्मणि हनः इति यद् गतसूत्रसम्बद्धं, तस्यापि अग्रे अनुवर्तनं स्यादेव, परन्तु गतसूत्रे यत् कर्मणि अस्ति तस्यापि अत्र अनुवर्तनं स्यादेव। अगर यदि तस्यापि अत्र अनुवर्तनं जातं, तर्हि तु सः एव अर्थः अत्रापि उपलब्धः भविष्यति। कः? नाम एषः इनिः कर्मार्थे भविष्यति, कर्तृर्थे न भविष्यति। एषः इनिः अपेक्षितः कर्मार्थे एव। अतः पुनः कर्मणि ग्रहणेन तत्र पुनः व्यवस्था कृता, नाम अत्र कर्मण्युपपदे तावदेव। कर्मण्युपपदे तत्र धातो इनि प्रत्ययः
परन्तु कर्तृर्थे एव कर्मार्थे न। अतः मध्ये यः पूर्वम् अपवादः आगतः, नाम क्विप् प्रत्ययः कर्मार्थे भवति इति अपवादः यः पूर्वम् आगतः कर्तृकृत इत्यस्य, तस्य अपवादस्य बाधनाय प्रकृते पुनः कर्मणि इति ग्रहणम् इति अत्र विवेकः करणीयः। पश्यामः, व्याख्याता अस्मिन् विषये किमपि कथयति वा? कर्मणीनि किमपि न कथयति, परन्तु एतद्व्याख्यानं तु तर्हि मदीयमेव जातम्। तर्हि महोदय तत्र एकक्षणम्, एतत् तत्त्वबोधनिकारः किमपि कथयति। एतच्च वार्तिक न न कुत्सितग्रहणम्। एतच्च वार्तिकं पुनः कर्मग्रहणसामर्थ्यात् लभ्यते। यत्कर्म क्रियया सम्बध्यमानं कुत्सामाह तत्रित्यर्थः। न न एषः तु भिन्नं किञ्चन कथयति। एषः कथयति एतद् वार्तिकं कर्मग्रहणसामर्थ्यात् लभ्यते। अस्तु, भवतु, तर्हि वयं बहु न विचारयामः, सामान्यतया अग्रे गच्छामः। अस्तु, भवती किं वदति? तत् कर्मार्थे अस्ति पूर्वम्, अत्र कर्त्रार्थे अस्ति इति आ, कथं जानीमः तत्र? तदेव न, गतसूत्रे तु कर्मणि हनः इत्यनेनैव कर्मणि इत्यस्य अनुवर्तनं सम्भवति खलु। सत्यं कर्मार्थे अस्ति इति कारणात् किल न तत्र न तु। न न नाम कर्मणि इत्यनेन यदि एषा उपपदसप्तमी यदि स्वीकरणीया कुत्र हम्म, कर्मण्यज्ञाख्यायाम् इत्यत्र, अस्तु। तर्हि उपपदसप्तमीं स्वीकर्तुं तु एतत् न युज्यते खलु। किमर्थं न युज्यते? यतोहि कर्मणि हनः इत्यतः कर्मणि इति अनुवर्तते एव खलु। तर्हि किमर्थं कर्मणि ग्रहणम्? अतः सिद्धे सति आरभ्यमाणः विधिनियमाय भवति। अनुवृत्त्या एव कर्मणि ग्रहणं सिद्धं भवति खलु। पुनः कर्मणि इति ग्रहणम् एतदर्थं यत् अत्र यः क्विप् विधीयते सः कर्मार्थेन, सः कर्तृर्थेन कर्मार्थे इति, एवं खलु। पूर्वं तु कर्मार्थे अस्ति किल, नास्ति? अस्ति अस्ति, सः अपवादः। सः अपवादः। मुख्यः उत्सर्गः कः? उत्सर्गः तु कर्तरि क्विप् कृत्। हाँ हाँ उत्सर्गः कर्तरि तु कर्त्रार्थे भवति क्विप् हा, प्रत्ययः सर्वदा किल। आम्। अतः एषः हाँ। अपवादः अत्रैव कार्यं करोति, कर्मण्यज्ञाख्यायाम् इत्यत्रैव कार्यं करोति। कर्मणीनि हम्म, विक्रियः इत्यत्र तु पुनः उत्सर्गसम्बन्धः एव। कः सः? कर्तरि कर्त्रार्थे। इति। हा, मया यथा हम्म, व्याख्यानं कृतं तथा व्याख्यायां न दृश्यते। व्याख्याता तु कथयति अत्र कर्मणि ग्रहणं नाम कर्मणीनि विक्रियः इत्यत्र कर्मणि इति ग्रहणं तत्र कर्मणि हनः इत्यनेनैव सम्भवति खलु। पुनः अत्र कर्मणि ग्रहणं कुतः? तदर्थं तत्त्वबोधिनीकारः तु कथयन्नस्ति यत् कर्मणि ग्रहणेन प्रकृते किं जातम्, एतद् वार्तिकं लब्धम् अस्ति, कुत्सितग्रहणं कर्तव्यम् इति तत्त्वबोधिनीकारः कथयन्नस्ति। परन्तु एकवारं काशिकामपि पश्यामः, सः किं कथयति सूत्र। न्यायबोधने न्याये तत्र न्याये तु किमपि उक्तं महोदय, एकवारं पश्यतु। कुत्र? न्यासे न्यायम् इति आहा, वदन्ति, तत् न्यासे न्यासे, क्षम्यताम्। कर्मणि निविक्रियः कर्म कर्मणि विक्रियः, अच्छा, दीर्घापेक्षितः। णीनि विक्रियः, आदौ मूलकाशिकाकारः कर्मणीनि वर्तमाने पुनः कर्मग्रहणं सम्यक् सम्यक्। काशिकातः एव तत्त्वबोधिन्यामपि उक्तं पुनः कर्मग्रहणं कुत्सितनिमित्ते कर्मणि यथा स्यात्। सम्यगेव, सम्यक्। अस्तु, लब्धं तर्हि। तर्हि मया कुत्सितनिमित्ते इत्युक्ते तद्वार्तिकं कुत्सितार्थे। वार्तिकं पठित्वा ज्ञास्यते। एवं वा, अस्तु। न्यासे अपि उक्तं महोदय, हा, एकवारं अस्तु। न्यासे, अच्छा, न्यासे किमपि न्यासे एकवारं पश्यतु। न्या अधोभागे अस्ति, तदेव तत्रैव अस्ति। कर्मणि हनः इत्यतः पुनः कर्मग्रहणम् इत्यादि। यत् कर्म क्रियासम्बद्धम् अनुभवत् कर्तुः कुत्सामावेदि तत् कुत्सानिमित्तं कर्म। न न, अत्र काशिकायाः एव व्याख्यानं कर्मग्रहणेन पुनः करणम् अनन्तरसूत्रे यत् कर्म प्रत्ययार्थत्वे अनिष्टं कर्मग्रहणं तन्निवृत्त्यर्थम्। हा, कस्मान्न भवति?
हा सत्यं तर्हि मया सम्यक् उक्तं खलु। अत्र पश्यन् न तदपि अस्ति, नाम एतद् वार्तिकारम्भसामर्थ्यात् कुत्सार्थोऽपि गम्यते, परन्तु अत्र पश्यन्तु, कर्मग्रहणम् अनुवर्तमाने, नाम कर्मणि हनः इत्यतः कर्मग्रहणम् अनुवर्तते खलु। पुनः कर्मग्रहणं नाम कर्मणि विक्रियते, तत्र पुनः कर्मग्रहणं यत् कृतम् अनन्तरसूत्रे यत् कर्म प्रत्ययार्थत्वे अनिष्टम्। आ, अनन्तरं सूत्रं किमस्ति, दृशेः क्वनिप् अस्तु। अनन्तरं सूत्रे, अनन्तरसूत्रे नाम इतः परं विद्यमाने सूत्रे यत् कर्मप्रत्ययार्थत्वे अनिष्टं कर्मग्रहणं, कर्मप्रत्ययार्थत्वे नाम कर्मप्रत्ययार्थत्वं तत्र न स्यात् इति अनिष्टं कर्मग्रहणं यत् तस्य निवृत्त्यर्थम्। हम्म, अस्तु, एषः किमपि इतोपि अन्यत् वदन्नस्ति। एषः अनन्तरसूत्रं प्रति अपि गतः, दृशेः क्वनिप्। तत्रापि प्रत्ययः यः अस्ति सः कर्मार्थकः न भवतु एतदर्थं। तर्हि तादृशं व्याख्यानं मया अत्र आदाय कृतः वर्तते। अस्तु भवतु, चिन्ता नास्ति, बहु किमपि अस्ति। सामान्यतया एतावत्तु वयं ज्ञातवन्तः एव यत् काशिकायां तत्त्वबोधिन्यां वा प्रधानरूपेण अत्र विद्यमानं कर्मणि इति पदम् कस्मिन् अर्थे, नाम किन्निमित्तम् इति चेत् एतेन कर्मणि इति पदेन कुत्सितग्रहणं कर्तव्यं, कुत्सार्थः निन्दितार्थः लभ्यते अतिरिक्तवचनेन इति कथयन्तः सन्ति शास्त्रकाराः, क्वचित् व्याख्यातारः। अनन्तरं विद्यमाने सूत्रे अपि व्यवस्थां प्रदर्शयन्तः सन्ति। तर्हि अहं चिन्तयामि एतावता पर्याप्तम् अत्र विचारः। अस्तु महोदय। एकक्षणं। तर्हि हम्म, सूत्रार्थः दृष्टः एव। अत्र वार्तिकमस्ति, कुत्सितग्रहणं कर्तव्यम्, नाम कर्मण्युपपदे विपूर्वकात् कृ धातोः इनिः यदि स्यात् कर्तृर्थे, तर्हि एषः इनिः कुत्सितार्थे स्यात्, निन्दार्थे स्यात्। नाम यस्य विक्रयणकर्मणि निन्दा गम्यमाना स्यात् तथा। उदाहरणेन इतोपि स्पष्टीभविष्यति, सोमविक्रयी इति अस्ति। तर्हि सोमं विक्रीतवान् इति विग्रहः अत्र, यतः भूतकाले भवति खलु एषः इन्। तर्हि सोम इति कर्मण्युपपदे वि उपसर्गपूर्वकात् क्री धातोः इनि प्रत्ययो भवति। तत् वि क्री इन् सार्वधातुकार्धधातुकयोः धातोः गुणः वि विक्रे इन् अयादेशः विक्रयिन् इति नकारान्तशब्दः सिद्धः भवति। विक्रयी विक्रयिणौ विक्रयिणः इत्यादीनि रूपाणि अत्र भवन्ति। एवं घृतं विक्रीतवान् घृतविक्रयी, तर्हि निन्दा अस्ति अत्र, नाम तत्र सोमस्य, तादृशस्य सोमस्य, सोमः नाम औषधविशेषः, तत्र बह्वीभिः आयुर्वेदस्य ओषधिभिः निर्मीयमाणः रसविशेषः। तर्हि तस्य विक्रयणं न कर्तव्यं, क्वचित् निषेधः स्यात्। तस्य विक्रयणं यदि क्रियते तद् दोषाय पापाय वा, तथापि कश्चन तस्य विक्रयणं करोति स्वार्थवशात् वा, धनमधिकं लप्स्यते इति कारणात् वा। अतः तत्र निन्दाप्रसङ्गः स्यात्, कुत्सा स्यात्, कुत्सा नाम निन्दा, कुत्सितत्वं तत्र स्यात्, निन्दनं तत्र स्यात्। सः अर्थः अपेक्षितः, नाम सः अर्थः अत्र आयाति। नाम वाङ्मये सोमविक्रयी इति इनि प्रत्ययान्तस्य प्रयोगः निन्दार्थे कृतः वर्तते। नाम तादृशस्य सोमस्य, यस्य सोमस्य तत्र विक्रयः न करणीयः, अतः तादृशं घृतं यस्य घृतस्य विक्रयणं न करणीयं तथापि करोति, तत् कुत्सितं निन्दितं कार्यम् अस्ति। अतः
एवं तत्र कुत्सा निन्दा गम्यमाना भवति इति नाम निन्दाप्रसङ्गे एव एषः इनि प्रत्ययान्तः प्रयोगः वाङ्मये कृतः वर्तते इति भावः। यद्यपि तत्र सोमस्य विक्रयणम् अस्ति यागादिषु, यथा भूषणसारे पठितं खलु, अरुणया पिङ्गाक्ष्या एकहायन्य सोमं क्रीणाति स्मर्यते। आं महोदय। तर्हि तत्र सोमयागाय हम्म, तत्र भूषणसारे सत्यं। सोमक्रयणं कथं करणीयं भवति? अरुणा काचित् पिङ्गाक्षी गोवत्सा हम्म, दीयते मूल्यत्वेन। तां गोवत्सां प्रदाय सोमं स्वीकुर्मः। अतः तन्न कुत्सितं, परन्तु अन्यविधप्रसङ्गे क्वचित् सोमस्य विक्रयणं किमपि अन्यविधस्वार्थाय अथवा दुष्टाय कार्याय अधर्माय वा क्रियते यदि, तर्हि तत्र निन्दाप्रसङ्गः भवति। तत्रैव एषः णिनिः। अन्यथा तु तत्र भिन्नभिन्नप्रत्ययाः भवन्ति अथवा वाक्यप्रयोगः तत्र करणीयः भवति इति भवति। प्रत्युदाहरणं किमपि काशिकायाम् उक्तं वा? तत्र नास्ति, घृतविक्री सोमविक्री तदेव उक्तं वा? पश्यन्तु। कर्मणि इह न भवति इति उक्तं कर्ममात्रे मा भूत् सोमविक्रये इह न भवति धान्यविक्रायः। हा हा हा, अत्र विक्रीय। निन्दा नास्ति। हा, धान्यस्य विक्रयणं करोति सः, निन्दा अथवा नास्ति। सोम तादृशसोमविक्रयण यत्र वस्तुतः यागार्थम् अरुणां पिङ्गाक्षीं स्वीकृत्य सोमं ददाति, तर्हि तादृशप्रसङ्गे निन्दा नास्ति। अतः सः अपि सोमविक्रायः भवितुमर्हति इति। एषः अण्णन्तः प्रायः कर्मण्यण इत्यनेन। हम्म, हम्म, अस्ति। तर्हि स्पष्टं मान्यः? महोदय, घृतम् इत्यस्य विक्रयणं किमर्थं न करणीयम्? न करणीयमिति नास्ति, परन्तु कस्मिंश्चित् प्रसङ्गे न करणीयम् यदि हम्म, तथा निषेधः अस्ति। उदाहरणाय यागस्यैव कश्चन प्रसङ्गः स्यात्। तत्र यागे कपिलाधेनुः या वर्तते तस्याः घृतमपेक्षितम् इत्यस्ति। अपि च धर्मशास्त्रनियमः तथा भवितुमर्हति यत् कपिलायाः गोः घृतं यदस्ति, यथा मम गृहे अस्ति नन्दिनी, सा कपिला गौः अस्ति। तस्याः गोः घृतस्य विक्रयणं न करणीयम्। तद् दानकार्याय यागकार्याय एव दातव्यम्। तथापि कश्चन करोति स्वार्थवशात्, तर्हि तत्र निन्दाप्रसङ्गः गम्यते। तद् घृतविक्रयी इति तत्र वक्तव्यम् अस्तु इत्यस्ति। अस्तु। सन्दर्भानुसारेण प्रसङ्गानुसारेण प्रयोगः। अस्य अयं नार्थः यत् घृतस्य विक्रयणमेव न करणीयं न, परन्तु क्वचित् तत्र शास्त्रीयाः विधिनिषेधाः भवन्ति खलु। कस्मिंश्चित् निषेधे सत्यपि तत् कार्यं यदि क्रियते तर्हि तत्र निन्दा अथवा कुत्सा एव भवति खलु इति विवक्षा। सम्यक् मन्यः? आम् आं महोदय, अवगतम्। सूत्रमेकम् इतोपि पठामः। अवश्यं। सूत्रमस्ति दृशेः क्वनिप् इति। दृशेः इति इकानिर्देशः धातोः वर्तते, पञ्चम्यन्तमिदं पदं भवति। क्वनिप् इति तु प्रथमान्तम् अस्ति। कर्मणि हनः इत्यतः कर्मणि इत्यनुवर्तते, धातोः प्रत्ययः परश्च इति अधिकाराः अनुवर्तन्ते। भूते इति अवान्तराधिकारोऽपि अनुवर्तते। अत्र शेषपद अत्र कर्मणि हनः इत्यनेन कर्मणि इत्यस्य पूर्वसूत्रात् नास्ति किल, तत्र कुत्सितार्थे नास्ति इति कारणात् वा? तत्र तु कुत्सितग्रहणं कर्तव्यम् इति। हा, तत्र पूर्वसूत्रं कर्मणि विक्रियः इति अस्ति इति किल। कुत्सितग्रहणं कर्तव्यम् इति अर्थस्य ज्ञापनाय कर्मणि ग्रहणं कृतम् इति ओ एवम्, व्याख्यातारः अस्तु कथयन्तः अस्तु। सन्ति। अस्तु अस्तु, अतः अत्र न आवश्यकः अत्र तु विक्रियः। यः मुख्यः अधिकारः चलति सः एव सम्बद्धः भविष्यति।
कर्मार्थे अस्ति। आ, आ, कर्म। अस्तु अस्तु उपपदम्। अस्तु। तर्हि तत्र कर्मणि भूते इत्येव शेषपूर्णेन सूत्रार्थः उच्यते, नाम कर्मण्युपपदे दृशधातोः दृशिरप्रयक्षणे इति धातुरस्ति खलु। दृशधातोः क्वनिप् इति प्रत्ययः भवति कर्तृर्थे भूतकालार्थे च गम्यमाने इति। उदाह्रियते पारदृश्वा, पारदृश्वा इति। पारं दृष्टवान्, पारः अवारः। चिन्तयन्तु मध्ये नदी अस्ति, नद्याः अत्र एकं तटमस्ति, एकं च तटमत्र अस्ति। तर्हि अस्य तटस्य कृते एषः तटः पारः अस्ति, एषः तटः अवारः अस्ति। अत्र वयं यदि स्मः तर्हि एषः तटः अस्माकं कृते अवारः अस्ति, तत्र यदि तिष्ठामः तर्हि एषः तटः अस्माकं कृते पारः अस्ति इति। अ, बहु उत्तरभारतस्य बह्वीषु भाषासु एषः शब्दः यथावत् व्यवह्रियते, पारशब्दः। हमें पार जाना है, नाविक हमें अ, झील के उस पार लगा दो। हिन्द्यां श्रूयते अत्र पञ्जाबी भाषायामपि पारशब्दः अस्ति, राजस्थाने हरियाणवी हिमाचली मध्ये तु सर्वत्र अस्ति। पुनश्च पाकिस्तान उर्दू इत्यादिषु अपि पारशब्दः अस्ति, अस्मिन्नेव अर्थे अस्ति। अतः एकस्मात् स्थानात् अवारस्थानात् पारं यः दृष्टवान्, पारः च बहुविधरीत्या भवितुमर्हति। इहलोकात् परलोकविषयः अपि पारः भवितुमर्हति। अथवा अस्मात् स्थानात् किमपि अन्यस्थानं प्रति पाराख्यम् अथवा पारभूतं यत् स्थानं तत्र यः पश्यति दृष्टवान् सः पारदृष्ट्वा भवति। अतः अत्र पार इति उपपदे दृशधातोः क्वनिप् इति प्रत्ययः भवति। क्वनिपः वन् अवशिष्यते मान्यः। ककारस्य इति संज्ञा, इकारः उच्चारणार्थः, पकारस्य इति संज्ञा, वन् इति अवशिष्यते। पारदृश् वन् क्वनिपः कित्वात् धातोः पुगन्तलबोधस्य चेत्तिनेन गुणः न भवति ऋकारस्य। अतः पारदृश्वन् इति शब्दः यदा सिद्धः भवति तदा राजन् इति शब्दवत्, राजा राजानौ राजानः इतिवत् पारदृश्वा पारदृश्वानौ पारदृश्वानः इत्यादीनि रूपाणि भवन्ति इत्यस्ति अत्र भावः। महोदय, सम्यक् मन्यः। पारः यस्मिन् तटे वयं स्मः तत्र अवारः भवति वा, अवारः वा आवरः? अवारः, अवारः। अवारः, अस्तु अस्तु। तटः एव अपेक्षितः इति नास्ति। यथा चिन्तयतु भवत्याः गृहं यत्र अस्ति, तेन गृहेण सह प्रतिवेशिनः गृहमपि अस्ति। तर्हि प्रतिवेशिनी तत्र तिष्ठति, सम्मुखे अस्ति, भवती अपि फस्ट् फ्लोर् मध्ये अस्ति, प्रतिवेशिनी अपि फस्ट् फ्लोर् मध्ये अस्ति। तत्र वयं व्यवहारं कर्तुं शक्नुमः। ओ भवती पारे स्थित्वा किं करोति, आगच्छतु मम गृहम्, अद्य मिलित्वा भोजनं कुर्मः। तर्हि वा, सा वदति अस्तु न न न, अहं तु अवारे एव सम्यक् अस्मि, पारं न गच्छामि। अथवा अस्तु समुद्रे यथा अस्तु। स्मः, हम्म। समुद्रे यथा स्मः, अरे एषः पोतः कदा वा पारं प्राप्स्यति। अथवा टैटैनिक् पोतः तत्र ब्रिटेन्तः प्रस्थितः यदि कदापि पारं न प्राप्तवान्, मध्येव निमग्नः, किमपि एवं रीत्या प्रयोगाः सम्भवन्ति। अस्तु महोदय, तर्हि उदाहरणे भूतकालीय भूत इत्येव उक्तं, आ, परन्तु आ, कथं जानीमः भूत अस्ति इति? तत्र भूतार्थे अस्ति, प्रयोगः, प्रयोगः, प्रयोगः एव प्रयोगः अस्ति वा? पारदृष्ट्वा इति प्रयोगः हम्म, भूतकाले एव कृतः एवं तर्हि वाङ्मये। अस्तु अस्तु। व्याकरणं तु तस्य अन्वाख्यानं करोति। अतः अतः ज्ञायते अस्माकं मातृभाषा संस्कृतं नास्ति, अतः एवं प्रश्नः जायते कथं जानीमः इति। चिन्ता नास्ति, अतः एव तत्र बुद्धौ इदं संस्थापनीयं यत् ये शब्दाः आदौ प्रयुक्ताः सन्ति
तेषाम् अन्वाख्यानार्थम् एतद् व्याकरणम् एका कल्पना अस्ति तावदेव। अतः पारदृश्वा इति वाङ्मये भूतार्थे एव प्रयोगः कृतः, भूतकर्तृर्थे एव प्रयोगः कृतः अस्ति, वर्तमाने भविष्यति वा न कृतः अस्ति। अतः प्रयोगेण ज्ञायते नान्यः। आचार्य अत्र मनोरमवाक्यं किञ्चित् पश्यतु आचार्य। अत्र अस्ति आतो मनिन् क्वनिन्। वनि पश्चात् अन्येभ्यो दृश्यन्ते इत्येव क्वनिपि सिद्धे, नाम आभ्यां सूत्राभ्यामेव क्वनिप् प्रत्ययः सिद्धः भवति खलु। तत्सहचरितं तत्सहचरितमनिनादिव्यावृत्त्यर्थमिदः सोपपदाणबाध सोपपण पद अणादिबाधनार्थञ्च बाधनार्थ एषः रेफा अग्रे अपेक्षितः वदामि। नाम अनेनैव इतः पूर्वम् आतोमनिवनु पश्यति अन्येभ्यो दृश्यन्ते इति सूत्राणि सूत्रे स्तः खलु। तत्र क्वनिप् इति प्रत्ययः पठितः खलु। आम्। अन्येपि पठिताः मनिन्, हा? वनिप् त्रयः प्रत्ययः तत्र पठिताः। अतः एते त्रयो प्रत्ययाः अन्येभ्यो दृश्यन्ते इत्यत्रापि अनुवर्तते खलु। अतः अन्येभ्यो दृश्यन्ते इत्यनेन सूत्रेण एव पार उपपदे दृशधातोः अपि क्वनिप् सिद्धः भविष्यत्येव खलु। आ, आम्। तर्हि किमर्थं तत्र दृशेः क्वनिप् इति सूत्रारम्भः इति चेत् तत्सहचरितं तत्सहचरितं मनिनादिव्यावृत्त्यर्थं, नाम क्वनिप् प्रत्ययेन सह सञ्चरणं कुर्वन्तौ स्तः इतोपि द्वौ यौ प्रत्ययौ मनिप् क्वनिप् च, अपि च प्रायः विट् अपि अत्र आगच्छति अनुवृत्य, तदपि द्रष्टव्यम्। तयोः निवृत्त्यर्थं विच् अपि अस्ति। विच् अपि आगच्छति। तेषां निवृत्ति व्यावृत्त्यर्थं तेन अत्र अपेक्षितः। मनिन् यदि जातः तर्हि पारदृश्मन् पारदृश्मा इति अनिष्टं रूपं भविष्यति। वनिप् अपि नापेक्ष, वनिप् जातः चेत् धातोः गुणः भविष्यति, पारदर्श्वा इति भविष्यति तर्हि। विजपि नापेक्षितः, विच् यदि जातः तदापि धातोः गुणापत्तिः भविष्यति। अतः एते निवृत्ताः स्युः क्विबेव यथा स्यात्, तदर्थं तत्र एषः सूत्रारम्भः कृतः। सोपपद अणादिबाधनार्थं, किञ्च अणः अपि बाधः अत्र अपेक्षितः। कर्मण्यण् इत्यादि बाधनाय च अस्य सूत्रस्य सार्थक्यमस्ति इत्यभिप्रायः। स्पष्टं वा महोदय? धन्यवादः आचार्य। महोदय सत्यम्। अधोभागे अपि एकं वाक्यमस्ति न, निष्ठा तु भवति। निष्ठा तु भवत्येव, नाम निष्ठा संज्ञकः प्रत्ययः तु भविष्यत्येव, क्त अथवा क्तवतु। यथा पारं दृष्टवान् विग्रहे निष्ठा जातः खलु, दृष्टवान् इति अस्ति। भूतकाले अस्ति, हाँ, अस्तु। सोपपदप्रत्ययस्य एव अत्र पुनः क्विब् ग्रहणेन निवृत्तिः। नाम उपपदप्रत्ययस्य एव अत्र पुनः क्विब् ग्रहणेन, नाम कस्मिंश्चित् उपपदे सति अत्र क्विब् अपेक्षितः। अस्तु अस्तु। अतः क्विब् ग्रहणेन निवृत्ति भवितुमर्हति खलु। अतः तथापि सूत्रारम्भः कृतः चेत् निष्ठाप्रत्ययः तु भवितुम् अर्हत्येव इति भावः। पारं दृष्टवान् इति अस्ति हाँ, उदाहरणं तत्र। अस्तु। पार हाँ, निष्ठा क्तप्रत्ययः अपि अस्ति खलु। पारदृष्टः इति भवति वा? पारदृष्टः हम्म, तदपि भवितुमर्हति वा? विग्रहे तत्र क्तवतु अपि सम्भवति, पारं दृष्टवान् इति भावः। अस्तु महोदय। अन्यानि उदाहरणानि अपि काशिकायां दत्तं। हाँ, मेरदृष्ट्वा, परलोकदृष्ट्वा इति। अन्यानि अपि, यथा एतदेव उपपदमपेक्षितमिति नास्ति खलु, नास्ति अन्यानि किल, बहुविधानि अस्तु। उपपदानि। चलनचित्रं दृष्टवान्। चलनचित्र दृष्ट्वा दृष्ट्वा इति वक्तुं शक्नुमः वा तर्हि? निश्चयेन यथा उपपदं नास्ति अत्र खलु,
चलनचित्र दृष्ट्वा सर्वं दृष्टवान् सर्वदृष्ट्वा अस्तु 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 महोदय, हा एवं हा तथा रीत्या प्रयोगाः सम्भवन्ति। हा, अत्र परलोकदृष्ट्वा इति उक्तम्। अस्तु। आ, आ, परन्तु तत्र परलोकं दृष्टवान् इति एव अर्थे अस्ति किल तत्र तु। हा भूतार्थ एव दृष्टवान्, अपेक्षितम्। हा भूतार्थे, परन्तु दृष्ट्वा इति क्वणि प्रत्ययं हम्म। योजयित्वा तत्र भूतार्थे प्रयोगः, हा, नूतनः स्वर्गं प्रयोगः। दृष्टवान् स्वर्गदृष्ट्वा अस्तु। किमपि तथा प्रयोगाः अन्येपि सम्भवन्ति। अस्तु अस्तु। सम्यक् मान्यः तर्हि आं महोदय, उत्तमम्। अग्रे पठामः तर्हि आम् अग्रिमकक्षायाम्। आं महोदय, अस्तु अग्रिमहस्ते। अस्मासु अमेज़ान् बेसिस् महोदयः कः अस्ति कृपया परिचयं वदतु महोदय, यदि भवान् शृणोति। म्यूट् अस्ति महोदय। अस्तु महोदय प्रायः न शृणोति। निद्राति अथवा म्यूट् न कर्तुं शक्नोति, चिन्ता नास्ति, स्वागतम् अस्ति, मङ्गलं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिमम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य 73तमः एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः नमो नमः शुभदिनम्।